स्नातस्याप्रतिमस्य मे ऋषिखरे सच्चा विभोः शैशवे रूपालोकनविस्मया रुतरस भ्रान्त्या क्षीरोदकशङ्कया वक्त्रं यस्य पुनः पुनः सजयति श्रीवर्धमानो चिनः हंसं सार्हतपद्मरेणुकपिश क्षीराणवा भोभृतै कुम्भैराप्सरसम्पयोदरबर प्रस्पादिभिः कञ्चनैः येषां मन्दरत्नशैलशिखरे जन्माभिषेकः कृतः सर्वैः सर्वसुरासुरेश्वरगणैस्तेषां न नतो क्रमन् वक्त्र प्रसूतं रचितं। द्वादशाङ्गं विशालं चित्रं बह्वर्थयुक्तं मुनिगणवृषभैर्धारितं बुद्धिमद्भिः मोक्षाग्रद्वारभूतं व्रजतरणफलम् ज्ञेयभावप्रदीपं भक्त्या नित्यं प्रपद्ये श्रुतमहमखिलं सार्वलोकैकसारम् निष्पङ्क व्योमनीलद्युतिमलसदृशं बालचन्द्राभदंष्ट्रं मत्तं घण्टारवेण प्रसृतमदजलं पूरयन्तं समन्तात् ूढो दिव्यनागं विचरति गगने कामदः कामरूपि यक्षः सार्वानुभूतिर्दिशतु मम सदा सार्वकार्येषु सिद्धिम्